अथ श्रीरघुवंशे महाकाव्ये चतुर्दशः सर्गः सञ्जीवनं मैथिलकन्यकायाः सौन्दर्यसर्वस्वमहानिधानम् शशाङ्कपङ्केरुहयोः समानम् रामस्य वन्दे रमणीयमास्यम् भर्तुः प्रणाशादथ शोचनीयम् दशान्तरम् तत्र समम् प्रपन्ने अपश्यताम् दाशरथी जनन्यौ छेदादिवोपघ्नतरोर्व्रतत्यौ उभाबुभाभ्याम् प्रणतौ हतारी यथाक्रमम् विक्रमशोभिनौ तौ विस्पष्टमस्रान्धतया न दृष्टौ ज्ञातौ सुतस्पर्शसुखोपलम्भात् आनन्दजः शोकजमश्रुबाष्पस्तयोरशीतम् शिशिरो बिभेद गङ्गासरैवोर्जलमुष्णतप्तम् हिमाद्रिनिस्यन्द इवावतीर्णः ते पुत्रयोर्नैरृतशस्त्रमार्गा नार्द्रानिवाङ्गे सदयं स्पृशन्त्यौ अपीप्सितं क्षत्रकुलाङ्गनानां न वीरसूशब्दमकामयेताम् क्लेशावहा भर्तुरलक्षणाहं सीतेति नाम स्वमुदीरयन्ति स्वर्गप्रतिष्ठस्य गुरोर्महिष्या बभक्तिभेदेन बधूर्बवन्दे उत्तिष्ठवत्सेननुसानुजोऽसौ वृत्तेन भर्ता शुचिना तवैव कृच्छ्रम् महत्तीर्ण इति प्रियार्हाम् तामोचतुस्ते प्रियमप्यमिथ्या अथाभिषेकम् रघुवंशकेतोः प्रारब्धमानन्दजलैर्जनन्योः निर्वर्तयामासुरमात्यवृद्धास्तीर्था हृतैः काञ्चनकुम्भतोयैः सरित्समुद्रान् सरसीश्च गत्वा रक्षः कपीन्द्रैरुपपादितानि तस्यापतन्मूर्ध्नि जलानि जिष्णोर्विन्ध्यस्य मेघप्रभवा इवापः तपस्विवेशक्रिययापि तावद् यः प्रेक्षणीयः सुतराम् बभूव राजेन्द्रनेपथ्यविधानशोभा तस्योदितासीत् पुनरुक्तदोषा स मौलिरक्षो हरिभिः ससैन्य स्तूर्यस्वनानन्दितपौरवर्गः विवेशसौधोद्गतलाजवर्षा मुत्तोरणामन्वयराजधानीम् सौमित्रिणा सावरजेन मन्दा माधूतबालव्यजनोरथस्थः धृतातपत्रो भरतेन साक्षादुपायसङ्घात इव प्रवृद्धः प्रासादकाला गुरुधूमराजिस्तस्याः पुरो वायुवशेन भिन्ना वनान्निवृत्तेन रघूत्तमेन मुक्ता स्वयं वेणिरिवाबभासे श्वश्रूजनानुष्ठितचारुवेषाम् कर्णीरथस्थाम् रघुवीरपत्नीम् प्रासादवातायनदृश्यवन्धैः
साकेत नारियोंजलिभिः प्रणेमुः स्फुरत् प्रभामण्डलमानसूयम् सा बिभ्रति शाश्वतमङ्गरागम् रराजशुद्धेति पुनः स्वपुर्यै सन्दर्शिता बह्निगते बभर्त्रा भेष्मानि रामः परिबर्हवन्ति विश्राण्यसौहार्दनिधिः सुहृद्भ्यः बाष्पायमाणो बलिमन्निकेतमालेख्यशेषस्य पितुर्बिवेश कृताञ्जलिस्तत्र यदम्ब सत्यान्नाभ्रश्यत स्वर्गफलाद्गुरुर्नः तच्चिन्त्यमानं सुकृतं तवेति जहारलज्जां भरतस्य मातुः तथैव सुग्रीव विभीषणादि नुपाचरत् कृत्रिमसंविधाभिः सङ्कल्पमात्रोदितसिद्धयस्ते क्रान्ता यथा चेतसि विस्मयेन सभाजनायोपगतान् स दिव्यान् मुनीन् पुरस्कृत्य हतस्य शत्रोः शुश्रावतेभ्यः प्रभवादिवृत्तम् स्वविक्रमे गौरवमादधानम् प्रतिप्रयातेषु तपोधनेषु सुखादविज्ञातगतार्धमासान् सीता स्वहस्तोपहृताग्र्यपूजान् रक्षः कपीन्द्रान् विससर्ज रामः तच्चात्मचिन्ता सुलभं विमानं हृतं सुरारेः सह जीवितेन कैलाशनाथोद्बहनाय भूयः पुष्पं दिवः पुष्पकमन्वमंस्त सर्वासु मातृष्वपि वत्सलत्वात् स निर्विशेषप्रतिपत्तिरासीत् षडाननापीतपयोधरासु नेता च मूनामिव कृत्तिकासु तेनार्थवान् लोभपराङ्मुखेन तेन घ्नता विघ्नभयं क्रियावान् तेनासलोकः पितृमान् विनेत्र तेनैव शोकापनुदेन पुत्री स पौरकार्याणि समीक्ष्य काले रेमे विदेहाधिपतेर्दुहित्रा उपस्थितश्चारुबपुस्तदीयं कृत्वोपभोगोत्सुकयेव लक्ष्म्या तयोर्यथा प्रार्थितमिन्द्रियार्था नासे दुषोः सद्मसुचित्रवत्सु प्राप्तानि दुःखान्यपि दण्डकेषु सञ्चिन्त्यमानानि सुखान्यभूवन् अथाधिकस्निग्धविलोचनेन मुखेन सीता शरपाण्डुरेण आनन्दयित्री परिणेतुरासि धनक्षरभ्यञ्जितदोहदेन तामङ्कमारोप्य कृशाङ्गयष्टिं वर्णान्तराक्रान्तपयोधराग्रां विलज्जमानां रहसि प्रतीतः पप्रच्छ रामां रमणोऽभिलाषम् सादष्टनीवारबलीनिहिंस्रैः सम्बद्धवैखानसकन्यकानि येष भूयः
कुशवन्ति गन्तुम् भागीरथीतीरतपोवनानि तस्यै प्रतिश्रुत्य रघुप्रवीर स्तदीप्सितं पार्श्वचरानुयातः आलोकयिष्यन्मुदितामयोध्याम् प्रासादमभ्रं लिहमारुरोह रिद्धापणं राजपथं सपश्यन् बिगाह्यमानां सरयूं च नौभिः विलासिभिश्चाध्युषितानि पौरैः पुरोपकण्ठोपवनानि रेमे स किंवदन्तीं वदतां पुरोगः स्ववृत्तमुद्दिश्य विशुद्धवृत्तः सर्पाधिराजोरुभुजोपसर्पं पप्रच्छभद्रं विजितारिभद्रः निर्बन्धपृष्टः स जगाद सर्वं स्तुवन्ति पौराश्चरितं त्वदीयम् अन्यत्र रक्षो भवनोषितायाः परिग्रहान्मानवदेवदेव्याः कलत्र निन्दा गुरुणा किलैव मभ्याहतं कीर्तिविपर्ययेण अयोघनेनाय इवाभितप्तं वैदेहि बन्धोर्हृदयं विदद्रे किमात्मनिर्बाधकथामुपेक्षे जायामदोषामुत सन्त्यजामि इत्येकपक्षाश्रयविक्लवत्वात् दासीत् सदोलाचलचित्तवृत्तिः निश्चित्य चानन्यनिवृत्तिवाच्यं त्यागेन पत्न्याः परिमाष्ट्रुमैच्छत् अपि स्वदेहात् किमुतेन्द्रियार्थाद्यशोधनानां हि यशो गरीयः स सन्निपात्यावरजान्हतौजास्तद्विक्रिया दर्शनलुप्तहर्षान् कौलीनमात्माश्रयमाचक्षे तेभ्यः पुनश्चेदमुवाच वाक्यम् राजर्षिवंशस्य रविप्रसूते रूपस्थितः पश्यत कीदृशोऽयम् मत्तः सदाचारशुचेः कलङ्कः पयोदवातादिवदर्पणस्य पौरेषु सोऽहं बहुलीभवन्त मपां तरङ्गेष्विव तैलबिन्दुम् सोढुं न तत्पूर्वमवर्णमीशे आलानिकं स्थाणुमिव द्विपेन्द्रः तस्यापनोदाय फलप्रवृत्ता उपस्थितायामपि निर्व्यपेक्षः त्यक्ष्यामि वैदेहसुतां पुरस्तात् समुद्रनेमिं पितुराज्ञयैव अवैमि चैनामनघेति किन्तु लोकापवादो बलवान्मतो मे छाया हि भूमेः शशिनो मलत्वे नारोपिता शुद्धिमतः प्रजाभिः रक्षोऽवधान्तो न च मे प्रयासो व्यर्थः स वैर प्रतिमोचनाय अमर्षणः शोणितकाङ्क्षया किं पदास्पृशन्तं दशति द्विजिह्वः तदेष सर्गः करुणार्द्रचित्तैर्न मे भवद्भिः प्रतिषेधनीयः
यद्यर्थिता निर्हृतवाच्य शल्यान् प्राणान् मया धारयितुं चिरम्बः। इत्युक्तवन्तं जनकात्मजायां नितान्तरूक्षाभिनिवेशमीशम्। न कश्चन भ्रातृषु तेषु शक्तो निषेद्धुमासि दनुमोदितं वा। स लक्ष्मणं लक्ष्मण पूर्वजन्मा विलोक्य लोकत्रय गीतकीर्तिः। सौम्येति चाभाष्य यथार्थभाषी स्थितं निदेशे पृथगादिदेश। प्रजावति दोहदशंशिनीते तपोवनेषु स्पृहयालुरेव। सत्त्वं रथी तद्व्यपदेशनेयां प्रापय्य वाल्मीकिपदं त्यजैनाम्। स शुश्रुवान् मातरि भार्गवेण पितुर्नियोगात् प्रहृतं द्विषद्वत्। प्रत्यग्रहीदग्रजशासनं तद् आज्ञा गुरूणां ह्यविचारणीया। अथानुकूलश्रवणप्रतीता मत्रश्नुभिर्युक्तधुरं तुरङ्गैः। रथं सुमन्त्रप्रतिपन्नरश्मि मारोप्य वैदेहसुतां प्रतस्थे। सा नीयमाना रुचिरान् प्रदेशान् प्रियं करो मे प्रिय इत्यनन्दत्। नाबुद्धकल्पद्रुमतां विहाय जातं तमात्मन्यसि पत्रवृक्षम्। जुगूह तस्याः पथि लक्ष्मणो यत् सव्येतरेण स्फुरता तदक्षणा। आख्यातमस्यै गुरुभावि दुःख मत्यन्तलुप्तः प्रियदर्शनेन। सा दुर्निमित्तोपगताद्विषादात् सद्यः परिम्लानमुखारविन्द। राज्ञः शिवं सा वरजस्य भूया द्वित्याशंसे करणैरवाह्यैः। गुरोर्नियोगाद्वनितां वनान्ते साध्वीं सुमित्रातनयोऽभिहास्यन्। आवार्यते वोत्थितबीचिहस्तैर्जह्नोर्दुहित्रा स्थितया पुरस्तात्। रथात् स यन्त्रा निगृहीतबाहात्तां भ्रातृजायां पुलिनेऽवतार्य। गङ्गानिषादाहृतनौ विशेषस्ततार सन्धामिव सत्यसन्धः। अथ व्यवस्थापितवाक् कथञ्चित् सौमित्रिरन्तर्गतबाष्पकण्ठः। औत्पातिकं मेघ इवाश्मवर्षं महीपतेः शासनमुज्जगार। ततोऽभिषङ्गानिलविप्रविद्धा प्रभ्रश्यमानाभरणप्रसूना। स्वमूर्तिलाभप्रकृतिं धरित्रीं लतेव सीता सहसा जगाम। इक्ष्वाकुवंशप्रभवः कथं त्वां त्यजेदकस्मात् पतिरार्यवृत्तः। इति क्षितिः संशयितेव तस्यै ददौ प्रवेशं जननी न तावत्। सा लुप्तसंज्ञा न विवेद दुःखं प्रत्यागतासुः समतप्यतान्तः।
तस्याः सुमित्रात्मजयत्नलब्धो मोहादभूत कष्टतरः प्रबोधः न चावदद्भर्तुरवर्णमार्या निराकरिष्णोर्बृजिनादृतेऽपि आत्मानमेव स्थिरदुःखभाजम् पुनः पुनर्दुष्कृतिनं निनिन्द आश्वास्य रामावरजः सतीं ता माख्यात वाल्मीकिनिकेतमार्गः निघ्नस्य मे भर्तृनिदेशरौक्ष्यं देवि क्षमस्वेति बभूव नम्रः सीतातमुत्थाप्य जगादवाक्यं प्रीतास्मिते सौम्यचिराय जीव बिडौजसा विष्णुरिवाग्रजेन भ्रात्रा यदित्थं परवानसि त्वम् स्वश्रूजनं सर्वमनुक्रमेण विज्ञापय प्रापितमत्प्रणामः प्रजानिषेकं मयि वर्तमानं सूनोरनुध्यायत चेतसेति वाच्यस्त्वया मद्वचनात् स राजा बह्नौ विशुद्धामपि यत्समक्षम् मां लोकवादश्रवणादहासीः श्रुतस्य किं तत्सदृशं कुलस्य कल्याणबुद्धेरथवा तवायं न कामचारो मयि शङ्कनीयः ममैव जन्मान्तरपातकानां विपाकविस्फूर्जथुरः प्रसह्य उपस्थितां पूर्वमपास्य लक्ष्मीं वनं मया सार्धमसि प्रपन्नः तदास्पदं प्राप्य तयातिरोषात् षोढास्मि न त्वद्भवने वसन्ति निशाचरोपप्लुतभर्तृकाणां तपस्विनीनां भवतः प्रसादात् भूत्वा शरण्या शरणार्थमन्यं कथं प्रपत्स्ये त्वयि दीप्यमाने किं वा तवात्यन्तवियोगमोघे कुर्यामुपेक्षां हतजीवितेऽस्मिन् स्यादरक्षणीयं यदि मे न तेज स्त्वदीयमन्तर्गतमन्तरायः साहं तपः सूर्यनिविष्टदृष्टि रूर्ध्वं प्रसूतश्चरितुं यतिष्ये भूयो यथा मे जननान्तरेऽपि त्वमेव भर्ता न च विप्रयोगः नृपस्य वर्णाश्रमपालनं यत् स एव धर्मो मनुना प्रणीतः निर्वासिताप्येव मतस्त्वयाहं तपस्वि सामान्यमवेक्षणीया तथेति तस्याः प्रतिगृह्यवाचं रामानुजे दृष्टिपथं व्यतीते सा मुक्तकण्ठं व्यसनाति भाराच्चक्रन्दविघ्ना कुररीव भूयः नृत्यं मयूराः कुसुमानि वृक्षा दर्भानुपात्तान् बिजहुर्हरिण्यः तस्याः प्रपन्ने समदुःखभाव मत्यन्तमासीदुरुदितं वनेऽपि तमभ्यगच्छ दुरुदितानुसारी
कभी कुशेद महरणाय यातः निषाद विद्धांडज दर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः तमश्रुनेत्रावरणं प्रमृज्य सीताबिलापाद् विरता वन्दे तस्यै मुनिर्दोहदलिङ्गदर्शी दाश्वांशुपुत्राशिषमित्युवाच जाने विसृष्टां प्रणिधानतस्त्वां मिथ्यापवादक्षुभितेन भर्त्रा तन्मा व्यतिष्ठा विषयान्तरस्थं प्राप्तासि वैदेहि पितुर्निकेतम् उत्खातलोकत्रयकण्टकेऽपि सत्यप्रतिज्ञेऽप्यभिकथनेऽपि त्वां प्रत्यकस्मात् कलुषप्रवृत्ता वस्त्येव मन्युर्भरताग्रजे मे तवोरुकीर्तिः श्वशुरः सखा मे सतां भवोच्छेदकरः पिता ते धुरिस्थिता त्वं पतिदेवतानां किं तन्न येनासि ममानुकम्प्या तपस्वि संसर्गविनीतसत्त्वे तपोवने भीतभयावसास्मिन् इतो भविष्यत्यनघप्रसूत रपत्यसंस्कारमयो विधिस्ते अशून्यतीरां मुनिसन्निवेशैस्तमोपहन्त्री तमसाम्बगाह्य तत्सैकतोत्सङ्गबलिक्रियाभिः सम्पत्स्यते ते मनसः प्रसादः पुष्पं फलं चार्तवमाहरन्त्यो बीजं च बालेयमकृष्टरोहि विनोदयिष्यन्ति नवाभिषङ्गा मुदारवाचो मुनिकन्यकास्त्वाम् पयोघटैराश्रमबालवृक्षान् संवर्धयन्ति स्वबलानुरूपैः अशंशयं प्राक्तनयोपपत्तेः स्तनन्धयप्रीतिमवाप्स्यसि त्वम् अनुग्रहप्रत्यभिनन्दिनीं ताम् वाल्मीकिरादाय दयार्द्रचेताः सायं मृगाध्यासितवेदि पार्श्वं स्वमाश्रमं शान्तमृगं निनाय तामर्पयामाश च शोकदीनां तदागमप्रीतिषु तापसीषु निर्विष्टसाराम् पितृभिर्हिमांशो रन्त्यां कलां दर्श इवौषधीषु ता इङ्गुदीष्णेहकृतप्रदीप मास्तीर्णमेध्याजिनतल्पमन्तः तस्यै सपर्यानुपदं दिनान्ते निवासहेतोरुटजं वितेरुः तत्राभिषेकप्रयता वसन्ति प्रयुक्तपूजाविधिनातिथिभ्यः वन्येन सावल्कलिनी शरीर पत्युः प्रजा सन्ततये बभार अपि प्रभुः सानुशयोऽधुना स्यात् किमुत्सुकः शक्रजितोऽपि हन्ता शशंश सीता परिदेवनान्त मनुष्ठितं शासनमग्रजाय
बभूव रामः सहसा सबाष्पस्तुषारवर्षेव सहस्यचन्द्रः कौलीन भीतेन गृहान्निरस्ता न तेन वैदेहसुता मनस्तः निगृह्य शोकम् स्वयमेव धीमान् वर्णाश्रमावेक्षण जागरूकः स भ्रातृसाधारण भोगमृद्ध राज्यं रजो रिक्तमनाः शशाश तामेक भार्यां परिवाद भीरोः साध्वीमपि त्यक्तवतो नृपस्य बक्षस्य सङ्घट्टसुखं वसन्ति रेजे सपत्नी रहितेव लक्ष्मीः सीतां हित्वा दशमुखरिपूर्णोपयेमे यदन्यां तस्या एव प्रतिकृतिसखो यत्क्रतूना जहार वृत्तान्तेन श्रवणविषयप्रापिणा तेन भर्तुः सा दुर्वारं कथमपि परित्यागदुःखं विषेः इति श्रीमत्कालिदासकृतौ रघुवंशे महाकाव्ये सीतापरित्यागो नाम चतुर्दशः सर्गः।